गोत्रोद्भवस्य ईश्वरः शर्मणः पुत्राय चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। निराकार साकार परानंद परशव गोत्रोद्भवस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य त्रिभुवनाधीश्वराय तत्त्वातीताय आर्तत्राणपरायणाय साक्षात् परमेश्वरस्वरूपाय श्री सुब्रह्मण्येश्वराय नामधेयाय वराय गोविंद गोविंद। ओम चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। परावरणजितान्तपराकाशपर्वासुदेव गोत्रोद्भवस्य विश्वम्भरः शर्मणोऽनत्रें चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। परानन्दचिदानन्द पराकाशपर्वासुदेव गोत्रोद्भवस्य परब्रह्मशर्मणः पौत्रीं चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। परावरणजितानन्द पराकाशपर्वासुदेव गोत्रोद्भवस्य कश्यपशर्मणः पुत्रीं चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। परावरणजितानन्द पराकाशपर्वासुदेव गोत्रोद्भवस्य कश्यपशर्मणः पुत्रीं चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। परानन्द चिदानंद पराकाशपर्वासुदेव गोत्रोद्भवस्य सकल सद्गुण संपन्नां साक्षात् महालक्ष्मी स्वरूपिणीं अखिलाण्डकोटि ब्रह्माण्डनायकीं तत्त्वातीतीं श्रीं वल्लीनाम्नीं कन्याम्। ओम चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। भार्गवत्स्यवन आप्नवमौरव जामदग्निमञ्चारुषेय प्रवरान्वित श्रीवत्सगोत्रोद्भवस्य निमिवंशोद्भवस्य योधव शर्मणोऽनत्रीं चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। भार्गवत्स्यवन आप्नुवाम औरव जामदग्निमञ्चारुषेय प्रवरान्वित श्रीवत्सगोत्रोद्भवस्य निमिवंशोद्भवस्य माधव शर्मणः पौत्रीं चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। भार्गवत्स्यवन आप्नुवाम औरव जामदग्निमञ्चारुषेय प्रवरान्वित श्रीवत्सगोत्रोद्भवस्य इन्द्रशर्मणः पुत्रीं चतुस्सागरपर्यन्तं गोमहादेवेभ्यः शुभं भवतु। भार्गवत्स्यवन आप्नुवाम औरव